इदानीं हरिश्चन्द्रनाटकं पश्यामः। अस्मिन् नाटके विश्वामित्रवसिष्ठयोः वाग्वादः, हरिश्चन्द्रस्य कष्टसहिष्णुता, दानव्रतं, विश्वामित्रद्वारा हरिश्चन्द्रस्य सत्यनिष्ठायाः परीक्षा च भवन्ति। ध्रुवप्रह्लादगणयोः बालाः हृदयस्पर्शीभावेन प्रदर्शयन्ति। इन्द्रलोके वसिष्ठ विश्वामित्र गौतमादि ऋषयः सभायां सन्ति। अप्सरसौ नाट्यद्वारा सभां रञ्जयतः। भवतां सत्कारेण वयं प्रसन्नाः। किमिच्छति भवान्? पृच्छतु। विश्वामित्रमहर्षे, वयम् अन्यत् किम् इच्छामः? सर्वलोकवासिनः सदाचारे भवेयुः इति इयं सभा आयोजिता। सर्वजनानुष्ठानं सर्वैः अपि आचरितुं योग्यं व्रतं किमपि अस्ति वा? कृपया वदन्तु। विश्वामित्र, भवान् महातपस्वी ज्ञानी, भवता ज्ञायते एव, कृपया वदतु। अल्पानाम् अल्पव्रतं, महतां महाव्रतं, तेषां योग्यतानुसारं व्रतं करणीयं। सर्वैः आचरितुं योग्यं समानव्रतं नास्ति एव। ब्रह्मस्य वसिष्ठ, अस्मिन् विषये भवतः किम् अभिमतम्? महेन्द्र, सर्वजनानुष्ठानं श्रेष्ठ सरलं च व्रतम् अस्ति, तदेव सत्यव्रतम्। किमुक्तं? सत्यव्रतं वा? आं महेन्द्र, सत्यमेव सकलार्थसाधकं, सकलसृष्टेः आधारभूतं सत्यमेव। सत्यं महर्षे, श्लाघनीयं वचनम् उक्तम्। नीतिः कथने सरला, आचरणं क्लेशाय, जगतः आधारभूतं सत्यं त्रिकरणपूर्वकं पालयितुं केनापि न शक्यते। सपद्यैव किमर्थम् अयं निर्णयः? महेन्द्र, सत्यमेव आचरन् सत्यशीलः भूलोके अस्ति। कः सः पुण्यशाली? सावधानं शृणोतु। महापराक्रमी अतुलैश्वर्यसम्पन्नः अयोध्यानाथः श्रीहरिश्चन्द्रचक्रवर्ती। कः सः सत्यसन्धः? हरिश्चन्द्रः वा? कुतः उपहासः? सः भवतां सूर्यवंशस्य एव राजा। किं तेन? अहं स्वजनपक्षपातं न करोमि। अस्मिन् विषये मम तु सम्मतिः सर्वथा नास्ति। ऋथालापेन सत्यस्य गोपनम् अशक्यम्। सः स्वप्नेऽपि असत्यं नावदति। चक्रवर्तिपदे यावत् तिष्ठति तावत् सर्वेऽपि सुगुणाभिरामः एव। सर्वाधिकारशून्यः दारिद्र्ये पतति, तदा एव सत्यनिष्ठा प्रकाशते। हरिश्चन्द्रः कष्टे दुःखे अपि सत्यमार्गं न त्यजति। यदि हरिश्चन्द्रः सत्यमार्गाच्युतः वेदविद्यां त्यक्त्वा शिखायज्ञोपवीतं निष्कास्य दक्षिणाभिमुखं गमिष्यामि। किं न त्यजति हरिश्चन्द्रे? तावान् विश्वासो वा भवतः? भवतां सम्मुखे एव तं पीडयित्वा अकार्याणि कारयित्वा सत्यभ्रष्टं करिष्यामि।
यदि न शक्तं मम तपोबलं तस्मै एव प्रदास्यामि। एषा मम प्रतिज्ञा। हरिश्चन्द्रः दानव्रतं गृहीतवान् भवति। हरिश्चन्द्रः यः कोऽपि आगत्य यत्किमपि पृच्छति चेदपि दानं करिष्यामि इति सङ्कल्पं कृतवान् भवति। तत्र साक्षात् शिवः हरिश्चन्द्रं परीक्षितुं सन्न्यासीवेषेण आगच्छति। अस्माकम् अयोध्याराज्यम् अद्य धन्यम्। सूर्यवंशप्रदीपकः राजा हरिश्चन्द्रः शतं राजसूययागान् कृत्वा दिव्यमहिमायुतं मणिं प्राप्तवान्। स्वार्थाय न, लोकहिताय एव। गुरुवर्य, सर्वमिदं भवतः आशीर्वादस्य फलम्। धर्ममार्गे भव, लोककल्याणं साधय। स्वागतं मुनिवर्य। हरिश्चन्द्र, भवान् दानव्रतं गृहीतवान् इति श्रुतं। सत्यं स्वामिन्, भवान् किमिच्छति? अहं तु निष्कामयोगी, परन्तु भवतः कीर्तिं श्रुत्वा ममापि इच्छा उत्पन्ना। किम् अभिमतं भवतः? आज्ञापयतु स्वामिन्। पृष्ठं चेत् महदेव प्रष्टव्यम् इत्युच्यते, पृच्छामि चेत् ददाति वा? निःसङ्कोचं दास्यामि। तर्हि इदं यज्ञफलं दिव्यमणिं मह्यं ददातु। अहो भाग्यं, सन्तोषं दास्यामि। महाराज, एषः अमूल्यमणिः। मणिना राज्यं समृद्धं, रोगमुक्तं, धनयुक्तं च भवति। देवेन्द्रस्य सामर्थ्यं महाराजाय ददाति। एतादृशं यज्ञफलम् अन्यस्मै ददाति किम्? सत्यकीर्ते, चिन्तां मा कुरु। यः सर्वलोकक्षेमं न इच्छति तादृशः एतं मणिं न पृच्छति। अनर्हाय दीयते चेदपि तस्य स्वीकरणशक्तिः न भवति। एषः निश्चयेन महात्मा एव। विजयोस्तु राजन्, विजयोस्तु। महाराज, योगेश्वरस्य दर्शनेन मम चित्ते विशिष्टा अनुभूतिः सञ्जाता। सत्यं देवि, योगिनः दर्शनेन वयं धन्याः। नमः शिवाय। ओह, महर्षिः विश्वामित्रः, नमो नमः, स्वागतम्। भवताम् आगमनेन अस्माकं राज्यं पावनम्। अहं धन्यः, सुखासीनो भवतु। आयुष्मान् भव, निरन्तरं धर्मपरायणं भवन्तं दृष्ट्वा गर्वः भवति। इदानीं वयम् आर्यार्थिनः समागताः। आज्ञापयतु स्वामिन्, रसा पालयामि। वयं किञ्चन महायागम् आरब्धवन्तः, तदर्थम् अपेक्षितं धनं भवतः सकाशात् प्राप्तव्यम् इति सङ्कल्पः। हरिश्चन्द्रप्रभो, अस्माकं गुरुवर्यः इतः सूचयति चेदेव कुबेरः धनवृष्टिं करोति, परन्तु भवतः धनं प्राप्तव्यम् इति विशेषाग्रहः। न, विशेष अनुग्रहः। धन्यः,
आज्ञापयतु मुनिवर्या यत् धनम् अपेक्षितम्। आजानुबाहुः जनः बलिष्ठगजम् आरुह्य एकां नाणकम् आकाशे क्षिपति चेत् तत् यावत्तु परिगच्छति तावत् उन्नतः धनराशिः दातुं शक्नोति वा? अस्मिन् क्षणे एव तावान् धनराशिः भवताम् अधीनः। प्राप्ते अवसरे स्वीकृत्य गमिष्यामि। इदानीं धनम् अत्रैव भवतु। यथा आज्ञापयति महर्षे। विश्वामित्राय हरिश्चन्द्रः सर्वमपि राज्यं दानरूपेण ददाति। परन्तु पूर्वं ददामि इति प्रतिश्रुतं महद्धनं दातव्यमेव इति विश्वामित्रः पृच्छति। राज्यभ्रष्टः हरिश्चन्द्रः पत्नीपुत्राभ्यां सह काशीनगरम् आगच्छति। तेन सह विश्वामित्रशिष्यः नक्षत्रिकः धनं प्रतिग्रहीतुम् आगतवान् भवति। हरिश्चन्द्र, एकमासस्य अवधिः समाप्यमानः अस्ति, शिष्टं धनं कुत्र? निश्चयेन ददामि महानुभाव। भोः भोः, काशीनगरस्य महाजनता, श्रूयतां श्रूयताम्। एषा मम पत्नी चन्द्रमती, अयोध्याराज्ञी आसीत्। इदानीं श्रद्धया भवतां सेवां करोति। कोऽपि धनं दत्त्वा दासीरूपेण कृपया क्रीणातु। कृपया। चन्द्रमती देवी, अहं क्रीणामि। धनं न्यूनमस्ति, इतोपि आवश्यकम्। ददामि महानुभाव, ददामि। भोः काशीजनता, अहम् अयोध्यायाः पूर्वराजः हरिश्चन्द्रः। इदानीं दासः भूत्वा भवतां सेवां कर्तुं सिद्धः। कोऽपि धनं दत्त्वा मां क्रीणातु, कृपया। श्रद्धया सेवां करोति वा? आम् प्रभो। यदि मम गुरोः वाक्यश्रवणम् अकरिष्यत् तर्हि एषा दशा न अभविष्यत्। इदानीमपि न ददामि इति वदतु, नष्टं सर्वम् अनुक्षणं प्राप्नोति। यावत् पर्यन्तं सत्यं मम हृदये भवति तावत् पर्यन्तं मम किमपि न नष्टम्। अहं सत्यधनः एव। एवं सत्यरक्षणार्थं पत्नीं पुत्रम् आत्मानं च हरिश्चन्द्रः विक्रीणाति। सत्यसन्धतां विश्वे प्रमाणीकृत्य चिरस्थायी यशः प्राप्नोति।